क्वचितथ तपनोपरागकाले पुरिनिदधत्कृतवर्मकामसूनो यदुकुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाख्यं बहुतरजनताहिताय तत्र त्वमपि पुनन्विनिमज्य तीर्थतोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलथा कुरु पाण्डवादिमित्रैः तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदित भवता हृतिप्रकारैः अतिमुमुदे सममन्यभामिनीभिः तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकातुपगम्य मानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधूः सरसं त्वमन्वयासीः सपदि च भवति क्षणोत्सवेन प्रमुषितमानहृदां नितम्बिनीनाम् अतिरसपरिमुक्तकञ्जुलीके परिचयहृद्यतरे कुचेऽन्यलैषीः रिपुजनकलहैः पुनः पुनर्मे समुपगतैरियति विलम्बनाभूत् इति कृतपरिरम्भणे त्वयिद्राक् अतिविवशा खलु राधिका निलिल्ये अपगतविरहव्यथास्तदाताः रहसि विधाय ददाथ तत्त्वबोधम् परमसुखचितात्मकोऽहमात्मेति उदयतु वस्फुटमेव चेतसीति सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवतुद्धवोपदेशैः समभवतमुतः परं तु तासां परमसुखैक्यमयी भवद्विचिन्ता मुनिवरनिवहैस्तवाथ पित्रा दुरितशमाय शुभानि पृच्छमानैः त्वयि सति किमिदं शुभान्तरैरिति उरुहसितैरपि याजितस्तदासौ सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहितास्त्रिमासमात्रं भवदनुशङ्करसं पुरेव भेजुः व्यपगमसमये समेत्य राधां दृढमुपगूह्य निरीक्ष्य वीतखेदां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।